या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां चाद्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ सर्वेषाम् आगतानां स्वागतं करोमि। वयं महाकवेः कालिदासस्य रघुवंशस्य प्रथमसर्गस्य अध्ययनं कुर्मः। एतावत् पर्यन्तं 34 श्लोकानाम् अध्ययनं वयं कृतवन्तः। एकेन साररूपेण वयम् एतावत् पर्यन्तं जाताः श्लोकाः वयं तस्य पुनरावर्तनं कुर्मः। यथा मया यत् श्लोकः पठितः वागर्थाविव सम्पृक्तौ, अनेन श्लोकेन कवि कालिदासः महाकाव्यस्य आरम्भं करोति। सः किं करोति? वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सः शब्द अर्थयोः सम्यक् ज्ञानाय जगतः माता पितरौ उमामहेश्वरौ प्रणमति। किमर्थं प्रणमति? यतोहि एतत् बृहत् कार्यं सः आरभते। तस्य कृते अर्थस्य शब्दस्य भण्डारः आवश्यकम्। अतः सः पार्वती परमेश्वरौ प्रणम्य यथा एतादृशं ज्ञानं मया लभ्यते इति सः प्रणमति। अनन्तरं श्लोकद्वयेन सः स्वस्य अहङ्कारम् अपि परिष्करोति। क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः। अनेन सः वक्तुम् इच्छति यत् कुत्र सूर्यवंशः, अहम् एकः लघुकविः, तथापि अहम् एतत् कार्यं कर्तुं गच्छामि। सर्वे मां हसेयुः इति अहं जानामि, तथापि अहं करोमि। यथा मम मनसि आगच्छति बहवः गुणाः, तेषां गुणाः मया श्रुताः, अनेन अहं प्रेरितो सन् अहं कार्यं कर्तुं प्रभवामि इति सः वदति। पञ्चभिः श्लोकैः सह रघूणाम् अन्वयं वक्ष्यति। कीदृशाः रघवः आसन् तस्मिन् समये? यथा विधिहुताग्नीनाम् आनाकरथवर्तमनाम् आसमुद्रक्षितीशानाम् एतादृशानां रघूणाम् अन्वयं सः वक्तुमिच्छति, विवक्षति। एकादश श्लोकतः महाकाव्यस्य स आरम्भं करोति। मनोः वंशे तस्य मनुः कीदृशः आसीत्? माननीय मनीषिणः, प्रथमः पुरुषः, प्रथम राजा अपि। भवान् अनन्तरं स्क्रीन् न दृश्यते। मया किमपि न शेर् कृतम् एतावत् पर्यन्तम्। ओके। अनन्तरं ये श्लोकाः अस्माभिः अधीताः, अतः
मया किमपि न शेर् कृतम्। पुनः एतस्मिन् पवित्रे वंशे इतोपि पवित्रतरः दिलीपस्य जन्म अभवत्। कीदृशः आसीत् सः? कविः वदति, व्यूढोरस्क वृषस्कन्दः शालप्रांशुर्महाभुजः। आकारः कीदृशः आसीत्? महाबलवान् महाबुद्धिवान् अपि आसीत्। यथा आकारः यथा बलम् आसीत् तथा प्रज्ञा अपि आसीत्। आकारसदृशो प्रज्ञः सः आसीत्। अनन्तरं तस्य राज्य कथं सः वहति, राज्यपालनं कथं करोति, तस्य प्रज्ञा कीदृशी आसीत्, एतादृशानां वर्णनं कवि करोति। राज्ञः प्रजावात्सल्यं कथमासीत्, सर्वे प्रजाः तस्य राज्ये सुखिनः भवन्ति, सर्वे राज्यं सर्वेभ्यः सम्यक् ज्ञानं प्रददाति, तस्य भरणं पोषणं तेषां भरणं पोषणमपि करोति। सम्यक् यदा ते दण्डनं किमपि दोषं करोति चेत् सम्यक् दण्डन् अपि विदधाति। अतः तस्य राज्ये चोरी इति शब्द अथवा तस्कर्ता इति शब्द केनपि न दृष्टा। तस्कर्ता इति शब्दः अस्ति इति सर्वे जानन्ति एव, परन्तु व्यवहारिकरूपेण न किमपि दृष्टा, यतोहि सम्यक् दण्डं विदधाति। अन्ये राजानः ये सन्ति, ते राजानः दिलीपस्य यशः न प्राप्तुं शक्यन्ते, यतोहि तेषां राज्ये एतादृशः न ते शासनं दण्डनं न कर्तुं शक्नुवन्ति। अतः इदानीं तस्य राज्यस्य वर्णनम् आरब्धम्। कीदृशः तस्य राज्यं रक्षितमासीत्? सर्वतः सागराः एव। स वेला वप्रवलयां परिखीकृतसागराम् अनन्यशासनामुर्वीम् एकपुरीमिव शशास इति सः कविः वदति। सर्वत्र समग्रां पृथिवीं तस्य राज्यमासीत्। समग्रायाः पृथिव्याः भूभागः तस्य राज्यः। तस्य कथं तस्य रक्षणं करोति? प्रकृतिः एव कथं रक्षणं करोति? सर्वतः सागराः एव जलखातरूपेण तस्य रक्षणं करोति। All the oceans and seas were protecting his kingdom like a trench. Although the sagaras are not dug up, but they were acting as a trench just to protect his entire kingdom from all sides. समुद्रतटानि वेला वप्रवलयां। वेला इत्युक्ते तटानि अपि। सर्वतः तस्य राज्यस्य एकं भित्तिरूपेण रक्षणं करोति। यथा वयं किमपि दुर्गं प्रविशामः तर्हि किं भवति? आदौ एक भित्तिः भवति, अनन्तरं जलखातः भवति। युद्धसमये वा रात्रिसमये तस्य खातस्य उपरि यत् किमपि सेतुः टेम्पररी सेतुः अस्ति, ते सर्वे निष्कासयन्ति। अनन्तरं तस्य तरणं कर्तुम् अशक्यं भवति, यतोहि जलखाते जलचराः सन्ति। अतः न कोऽपि तरणं कर्तुं शक्नोति। परन्तु अस्मिन् राज्ये तु सागरः एव जलनिखाताः इति कविः वदति। एतादृशस्य दिलीपस्य एका पत्नी अपि आसीत्, मगधवंशजा सा। तस्याः नाम सुदक्षिणा। यथा नाम तथा गुणः।
औदार्यं दाक्षिण्यं तस्याः आसीत् अथवा परछन्दानुवर्तनम् परेषाम् इच्छा अनुवर्तिनी सा अत्र परेषाम् इत्युक्ते तस्य पत्युः यथा इच्छा भवति तादृशीमेव तस्याः अपि वर्तनं भवति अतः पत्युः सदृशम् इति भवति अनयोः मध्ये कोऽपि भेदः नासीत् इति कविः वदति यः दिलीपः चिन्तयति तदपि सुदक्षिणा अपि चिन्तयति इदानीं यथा वयं गतवर्गे पठितवन्तः द्वात्रिंशत् लीना महोदय प्रश्नः अस्ति वा लीला महोदय सर्वे द्रष्टुं शक्नुवन्ति वा आम् महोदय सम्यक्तया दृश्यते अस्तु लीना महोदय भवती हस्तं उन्नीतवती प्रश्नः अस्ति वा Do you have any question in mind that you want to ask? नास्ति इति मन्ये तस्याः ऑडियो नॉट येट कनेक्टेड दृश्यते सा श्रोतुं न शक्नोति अस्तु तर्हि गतवर्गे यान् श्लोकान् वयं पठितवन्तः एकवारं पुनस्मरणं कुर्मः कलत्रवन्तमात्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्ष्म्या च वसुधाधिपः अवरोध अस्मिन् अर्थे अन्तःपुरः हरम् आङ्ग्लभाषायां यदा वयं वदामः तस्मिन् काले राज्ञः बहवः पत्न्यः आसन् तस्य अवरोधे अपि बहवः स्त्रियः आसन् तथापि सः दिलीपः केवलं सुदक्षिणा एव तथा राज्यलक्ष्मी एताभ्याम् एव स्वं कलत्रवन्त्रं मन्यते स्म so he was believing himself to be a husband only of Sudakshina Manasvinya Dhradachitta पत्युः मनोनुसारिणि वर्तनम् अस्याः आसीत् तादृशः सुदक्षिणायाः सः पतिः आसीत् पुनश्च लक्ष्म्या अस्मिन् श्लोके राज्यलक्ष्मी इति वयं वक्तुं शक्नुमः तस्य राज्यं सामान्यरूपेण लक्ष्मेः पति वयं न वक्तुं शक्नुमः वयं जानीमः विष्णुः एव लक्ष्मेः पति भवति परन्तु राजा कथं भवति अनेन कारणेन वसुधाधिपः इति एकं पदं प्रयुक्तं वसुधायाः अधिपः अधिकं पालयति इति अधिपः यः वसुधां पालयति सः वसुधाधिपः वसुधा इत्युक्ते पृथिवी तस्य राज्यस्य अपि सः पतिः आसीत् इति अर्थः अतः राज्यस्य अपि पतिः तथापि सुदक्षिणायाः पतिः अपि सः आसीत् एताभ्यां सः स्वं कलत्रवन्त्रं मन्यते स्म अस्तु एतस्मिन् श्लोके शङ्का नास्ति खलु वयम् अधीतवन्तः अस्तु अनन्तरं श्लोके कविः किं वदति राजा सुदक्षिणा अपि पुत्राभिलाषी स्तः तस्यामात्मानुरूपायामात्मजन्म समुत्सुकः विलम्बितफलैः कालं सनिनाय मनोरथैः
तस्यामात्मानुरूपायामात्मजन्मसमुत्सुकः विलम्बितफलैः कालं सनिनाय मनोरथैः। सुदक्षिणा तस्या मनुवृत्त्यानुसारिणी सः तं सुदक्षिणा बहु यत् भवन्तः यदि अस्माभिः पूर्वं पठितं पत्युः चित्तानुवर्तिनी आसीत्। अतः दिलीपं सः अपि प्रीणयति आत्मानुरूपायां। यथा सः दिलीपः तेन सदृशी एव आसीत् इति अस्य पदस्य अर्थः। आत्मजन्म समुत्सुकः सः सुदक्षिणायां स्वस्य पुत्रस्य कथं जन्म भवेत्, कदा जन्म भवेत्, अनेन स उत्सुकः आसीत्। He was expecting that his wife Sudakshina beget him a putra or a son. Parantu tasya manorathaः किंचित् विलम्बः जातः। अतः मनोरथैः विलम्बितफलैः सः कालं निनाय। So कालं स यापितवान्. He was waiting and waiting for her wife Sudakshina, for his wife Sudakshina to beget him a son. But he was not forthcoming, and there were इच्छायाः पूर्तिः न भवति एतावत् पर्यन्तम्। अनेन तौ दम्पती स कालं स ज्ञाय इति यापितवन्तौ दम्पती यापितवन्तौ। अस्तु, अनन्तरं सः तेन तौ दम्पती किं कृतवन्तौ इति एतस्मिन् श्लोके कविः वदति। सन्तानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्विः सचिवेषु निचिक्षिपे। संतानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्विः सचिवेषु निचिक्षिपे। ते तौ संतान कामयमानः आस्ताम् क्षम्यताम्। यत् संतानार्थाय यत् किमपि अनुष्ठानं करणीयं चेत् समयः अपि दातव्यं भवति। अनेन कारणेन स्वभुजात् राज्यस्य कार्यभारं सचिवेषु निक्षिप्तवान् सः दिलीपः। धूर्जगतो जगतः धूः इत्युक्ते भारं, कूर्वी इत्युक्ते महत् भारम्। अत्र धूः इत्युक्ते अत्र स्त्रीलिङ्गे अस्ति चेत् गुर्वी अपि स्त्रीलिङ्गे भवति। यदा भारम् इति वदामः चेत् भारः चेत् गुरुभारः इति वक्तुं शक्नुमः। गुरुः भारः। जगतः राज्यशासनस्य बृहत् भारं यत् भवति तं भारं स्वभुजात् तेन अवतारिता अनन्तरं सचिवेषु तेन निक्षिप्तः। So he handed over the reign of his kingdom for some time to his ministers because they were going to do some anushtana or vidhi to get a son. Whatever puja anushtanam they wanted to do, for that they needed some time, and for that reason for some time the Rajyabhara was being handed over to their council of ministers. So एताः श्लोकाः अस्माभिः अधीताः पूर्वस्मिन् वर्गे। इदानीम् अद्यतनवर्गे वयं
नूतनः श्लोकाः वयं श्लोकान् वयं पश्यामः। मनसि कापि शङ्का अस्ति चेत् प्रष्टव्या। अस्तु। अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्। अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्। अन्नपूर्णा भगिनी अनुवदति वा? नमो नमः महोदय। नमो नमः। अथाभ्यर्च्य विधातारम् अथाभ्यर्च्य विधातारम् अथाभ्यर्च्य विधातारम् प्रयतौ पुत्रकाम्यया प्रयतौ पुत्रकाम्यया प्रयतौ पुत्रकाम्यया अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया अथाभ्यर्च्य विधातारम् प्रयतौ पुत्रकाम्यया तौ दं अथाभ्यर्च्य वदतु वदतु। अथाभ्यर्च्य विधातारम् प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य तौ दम्पती वसिष्ठस्य तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम् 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 तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम् तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम् तौ सम्पूर्णश्लोकं दम्पती वदति। अथाभ्यर्च्य विधातारम् प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्। उत्तमम्। मनोरमा भगिनी भगिनी वदति वा? सम्पूर्णश्लोकमेव सम्पूर्ण श्लोकमेव पठतु। अस्तु। अताभ्यर्च विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरो जग्मतुराश्रमम्। उत्तमम्। कृष्णप्रिया भगिनी। नमस्ते महोदय। नमस्ते। अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्। उत्तमम्। धन्यवादः। रीटा भगिनी अस्ति वा? रक्षा भगिनी वक्तुमिच्छति वा? नमो नमः। नमो नमः। अभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्। उत्तमम्। इदानीं पदच्छेदः न लेखनीयः, केवलं श्लोकं पश्यतु। अस्तु। केयूर् महोदय, भवान् अन्वयः पदच्छेदः कर्तुं शक्नोति वा? अन्म्यूट् भवतु। अथाभ्याच्य विधातारं प्रयतो पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्। पदच्छेदः पुत्रकाम्यया अन्वयः न करणीयः, पदच्छेदः आदौ पदच्छेदः करोतु। अथ अभ्यर्च्य विधातारं प्रयतो पुत्रकाम्ययाः तौ दम्पती वसिष्ठस्य गुरोर्जग्मतु आश्रमम्। न, अत्र गुरोः
जग्मतुः आश्रमम्। गुरोः जग्मतु आश्रमम्। उत्तमं। भुवनेश्वरी भगिनी सन्धिः कृपया वदतु। अभ्यर्च्य अत्र सवर्णदीर्घसन्धिः अस्ति। उत्तमम्। निराकारं प्रेतो पुत्रकाम्ययम्। अनन्तरं गुरोः जग्म, गुरोः अत्र गुरोर् इति विसर्गस्य रेफादेशः अस्ति। उत्तमम्। अनन्तरं जग्मतु, जग्मतुः जग्मतुः आश्रमम्, अत्रापि विसर्गस्य एकादेशः अस्ति। उत्तमं। जग्मतुः आश्रमम्। उत्तमम्। अस्मिन् श्लोके किं वक्तुम् इच्छति कविः? समापेदा सन्तानार्थाय यत् विधि अनुष्ठानं करणीयम्, अनेन राज्यभारं स्वस्य वा स्वेषां सिचिवेषु निक्षिप्य स्तः दम्पती सचिन्तयन्ति यत् अस्माकं गुरोः वसिष्ठस्य आश्रमं वयं गच्छामः, आवां गच्छावः। तो हि दिलीपेन किं कृतम्? अथ अभ्यर्च्य, अभिअर्च्य सम्यक् सम्पूज्य विधातारं ब्रह्माणं, य विधताति विधाता, ब्रह्माणं सम्पूज्य प्रयतौ पवित्रौ पूतौ पुत्रकाम्यया, पुत्रकाम्यति इति पुत्रकाम्यति इति एक काम्यच प्रत्ययः भवति। आत्मनः पुत्रः काम्यति इति पुत्रकाम्यति, तस्य पुत्रकाम्या इति शब्दः भवति। तस्य तृतीया विभक्ति पुत्रकाम्यया तौ दम्पती गुरोः वसिष्ठस्य आश्रमं प्रति गतवन्तौ इति श्लोकस्य अर्थः, सामान्यार्थः। आदौ तौ दम्पती किं कृतौ? विधातारस्य अर्चनं, पूजां कृता। अनन्तरं तौ दम्पती वसिष्ठस्य आश्रमं प्रति गतवन्तौ। एतदेव श्लोकस्य अर्थः। अवगन्तुं शक्यते वा? तस्मिन् श्लोके शङ्का नास्ति खलु? महोदय, हरि ओं महोदय। जग्मतु इत्यर्थे किं जग्मतु? हाँ, जग्मतु गमलु इति धातोः लिट् लकार प्रथम पुरुष द्विवचन रूपम। जगाम, जग्मतुः, जग्मुः। जग्मु परमपदस्य द्विवचनमस्ति। लिट् लकार प्रथम पुरुष द्विवचन। अथ अभ्यर्च्य, आफ्टर completing the worship or the puja of Brahma and being sanctified, the couple having the ichha or the desire of having a son, the couple went to their guru Vasishthasya ashramam iti श्लोकस्य अर्थः। अस्तु, अत्र सन्धेः विषये वयं दृष्टवन्तः। सामान्यार्थः भुवनेश्वरी भगिनी सामान्यार्थः पठतु कृपया। प्राप्तेः उपायं ज्ञातुं तदिच्छया ब्रह्माणं सम्पूज्य सुदक्षिणा दिलीपौ स्वकुलगुरोः वसिष्ठस्य आश्रमं गतवन्तौ। उत्तमम्। अवगम्यते वा? आम् आम्। तस्मिन् काले कोऽपि फर्टिलिटी सेंटर नासीत्। यत् किमपि कर्तव्यं स्वस्य कुलगुरोः एव प्रति गन्तव्यं भवति। यः गुरोः यत् किमपि आशीर्वादं सम्प्राप्य सर्व इच्छायाः पूर्ति भवति। अतः यत् किमपि मन्त्रणा करणीया वा आदेशः प्राप्तव्यः चेत् गुरोः गृहं गन्तव्यम्।
अस्तु भावार्थः मनोरमा भगिनी किञ्चित् भावार्थः पठतु। सचिवान् राज्य प्रशासनकार्ये नियोज्य पुत्रप्राप्त्यभिलाषेण तदुपायं ज्ञातुं च तौ राजदम्पती ब्रह्माणं सम्पूज्य स्वकुलगुरोः वसिष्ठमहर्षेः तपोवनं प्रति प्रस्थितौ। अवगन्तुं शक्यते वा? चिन्ता नास्ति। सम्यक् यदि शङ्का अस्ति चेत् पृच्छन्तु। न सिम्पल् अस्ति, सिम्पल् अस्ति। लघु अस्ति। तेजल् भगिनी अस्ति वा तत्र? आम्। इंग्लिश मीनिंग पठतु कृपया। Then being purified, the two, husband and wife, worship the creator of the world with the desire of obtaining a son, and then started for the hermitage of Vasishtha, their spiritual guide. उत्तमम्। इदानीम् अन्वयार्थः पश्यामः। अथ, when this sort of atha comes in a shloka, so this atha is a link between the purvatana shloka अथवा किमपि पूर्वं जायमानम् अस्ति. So what has happened sometime before or just in the previous shloka, atha. So atha in this case, after handing over the shasanam, Rajyabhar shasanam to his council of ministers. So by using the word atha, it has covered everything. Thus context of the previous shloka. Atha mantrishu Rajyabharam sansthapanart anantaram putra kamyaya putrichaya putrasya ichha taya prayatau tau पूतौ प्रयतौ इत्युक्ते पूतौ पवित्रौ तौ सुदक्षिणादिलिपौ दंपति जायापति जाया च पतिश्च जाया च पति च दंपति अत्र दम जायाः इति पदस्य दम इति आदेशः भवति अतः दंपति सर्वदा द्विवचने प्रयुक्तः अयं शब्दः always used in द्विवचनम्. It cannot be used in ekvachanam. Vidhataram brahmanam. तस्मिन् काले सर्वे ब्रह्माणम् एव अर्चयन्ति स्म. यतोहि सर्वत्र सर्वस्य प्रजानां पिता आसीत्. अतः सर्वे जनाः ब्रह्माणम् एव पूजयन्ति स्म. अभ्यर्च्य संपूज्य पूजयित्वा गुरोः वसिष्ठस्य आश्रमं कुलगुरोः वासस्थानं जग्मतुः ययतुः गतवन्तौ. यथा कृदन्तरूपं पश्यामः तर्हि गतवन्तौ अथवा ययतुः या इति धातु भवति ययतुः. इदानीं विभक्ति वाक्य विश्लेषणं कुर्मः. विभक्तिः का विभक्ति भवति इतस्मिन् विषये चर्चां कुर्मः. कः वदति? का वदति वा? अस्मिन् श्लोके अस्मिन् श्लोके क्रियापदं किम्? क्रियापदो जग्मतुः. जग्मतुः. उत्तमम्. इदानीं विभक्तयः. प्रथमा विभक्तौ पदच्छेदः अत्र क्रियमाणः अस्ति. पश्यन्तु. इदानीं दंपती तौ. उत्तमं. द्वितीया विभक्तौ विधातारम्. उत्तमम्. आश्रमम्. इदानीं
तृतीया अस्ति वा? तृतीया इस् पुत्रकाम्यया। पुत्रकाम्यया, उत्तमं। चतुर्थी? वसिष्ठस्य चतुर्थी? न तत् नास्ति। चतुर्थी नास्ति। पञ्चमी पञ्चमी अस्ति वा? नास्ति। पञ्चमी अपि नास्ति। तर्हि षष्ठी। वसिष्ठस्य वसिष्ठस्य गुरोः। वसिष्ठस्य वसिष्ठस्य गुरोः, षष्ठी विभक्ति। इदानीं अव्ययानि सन्ति वा? अव्ययं पदम् अथ अव्ययम् अभ्यर्च्य। अभ्यर्च्य, उत्तमं। ल्यबन्त, उत्तमम्। अत्र पश्यन्तु, क्रियापदं जग्मतुः, विभक्तिः प्रथमा विभक्तौ, दम्पती तौ प्रयतौ। प्रयतौ प्रयतौ इत्युक्ते पवित्रौ। विधातारम् आश्रमं द्वितीया विभक्तौ, तृतीया विभक्ति पुत्रकाम्यया, षष्ठी वसिष्ठस्य गुरोः, अव्ययम् अथ अभ्यर्च्य। अस्तु, इदानीं प्रयतौ अपि प्रथमा विभक्ति विभक्तौ द्विवचनम् अस्ति। द्विवचनं, प्रथमा विभक्ति द्विवचनं, यतोहि तौ इति पदस्य विशेषणरूपेण आगच्छति, अथवा दम्पती इति पदस्य विशेषणम्। इदानीम् आकाङ्क्षाक्रमेण अन्वयं वयं कुर्मः। अत्र पश्यन्तु, चित्रं पश्यन्तु। जग्मतुः, कौ जग्मतुः? तौ जग्मतुः। तौ जग्मतुः। कीदृशौ तौ? प्रयतौ पुनः आदौ तो दम्पती जग्मतुः, अनन्तरं तौ, अनन्तरं कीदृशौ तौ? प्रयतौ तौ दम्पती जग्मतुः। इदानीं किम् अनन्तरं वदतु? द्वितीया विभक्तेः प्रश्नः कथं जानीमः? द्वितीया विभक्ति कुत्र कुत्र प्रयुक्तं? किं जग्मतुः? कुत्र जग्मतुः? जो गम इति धातोः अकर्मक धातुः अस्ति। We cannot say kim. If we say he goes, we cannot say what goes. Kim jagmatuhu न भवति अत्र, कुत्र जग्मतुः इति भवति, where he is going. रामः गच्छति, रामः किं गच्छति इति न भवेत्, रामः कुत्र गच्छति इति भवतु। परन्तु अत्र यथा हि गत्यार्थक धातुः सन्ति अस्ति चेत् कुत्र सप्तमी विभक्तेः स्थाने द्वितीया विभक्तिः भवति, कर्मपदं प्राप्नोति। अतः कुत्र जग्मतुः? आश्रमं जग्मतुः। इदानीं सम्पूज्य, अत्र अर्थमस्ति खलु, अभ्यर्च्य। किं कृत्वा गच्छतु? अत्र अभ्यर्च्य, कम् अभ्यर्च्य? विधातारम् अभ्यर्च्य तौ दम्पती, तौ प्रयतौ दम्पती जग्मतुः। इदानीं कुत्र जग्मतुः? आश्रमं जग्मतुः। कस्य आश्रमं? वसिष्ठस्य आश्रमं। पुनः कस्य आश्रमं? गुरोः वसिष्ठस्य आश्रमं जग्मतुः। अस्तु, इदानीम् अन्वयः कथं भवति? अथ पुत्रकाम्यया प्रयतौ तौ दम्पती विधातारम् अभ्यर्च्य गुरोः वसिष्ठस्य आश्रमं जग्मतुः। सरलः श्लोकः अस्ति। इदानीं व्याकरणंशान् वयं पश्यामः। पुत्रकाम्यया इति पदम् अस्ति अत्र। आत्मनः पुत्रमिच्छति इति पुत्रकाम्यति। काम्यच् इति कश्चित् प्रत्ययः अस्ति। पुत्र इति शब्देन सह
यदा प्रयोगः भवति तर्हि पुत्रकाम्यति इति रूपं भवति। पुत्रकाम्या इति रूपम् अत्र स्त्रीलिङ्गे भवति। तया पुत्रकाम्यया, पुत्रकाम्यति इति पुत्रकाम्या तया, काम्यच् इति प्रत्यय। आकारान्त स्त्रीलिंग तृतीया विभक्ति एकवचन। So if you are just for the knowledge sake, you write that this is a kamyach pratyaya. Similar pratyaya you will come across with kyach pratyaya. Putriyati, atmanah putrah ichhati putriyati, and this is a putra kamyati iti bhavati, kamyach pratyaya. आकारांत स्त्रीलिंग शब्द तृतीया विभक्ति एक वचनम। दंपति, जाया च पतिश्च। Is it a samasta padam महोदय? हाँ, पुत्र काम्या, it is a samasta padam, na kamech putra, and it is a joint. When you are using kamech pratyaya, you are using the adding the kamech to subantam. So putra Okay, so adhikam there is no kamech samasa putra kamya. आकारांत स्त्री। दंपति, जाया च पतिश्च दंपति, जाया शब्दस्य दम इति आदेशः। कारांत दंपति शब्दः पुल्लिंग प्रथमा द्विवचनम्। सर्वदा द्विवचने एव अस्य प्रयोगः भवति। विधातारं, विदधाति इति विधाता तम। ऋकारांत विधातृ शब्दः पुल्लिंग द्वितीया विभक्ति एकवचनम्। विधातृ इति शब्दः ऋकारान्त। कोऽपि वदति वा धातु क भवति, प्रत्ययः क भवति, उपसर्गः क भवति? विधाता। जानाति वा? वि उपसर्ग, प्रत्ययः का धा इति धातु, प्रत्ययः वयं सर्वे जानीमः। धातृ का प्रत्यय? त्रिच् प्रत्यय, त्रिच् इति कर्तारूपेण भवति। णवुल् प्रत्यय तथा त्रिच् प्रत्यय कर्तारूपेण आगच्छति। यदा क गै इति धातुना सह वयं णवुल् प्रत्यय योजयामः चेत् गायकः इति पदं सिद्ध्यति। परन्तु यदा वयं त्रिच् प्रत्यय योजयामः तर्हि गाता इति भवति, गातृ इति शब्दस्य निर्माणं भवति। तादृशमेव विधाता, विधातृ इति शब्दः इति पदं भवति। विधाता इति प्रथमा विभक्तौ एकवचनं। विधाता, विधातारं, विधातारः। अस्तु। अथ अव्ययम् अभ्यर्च्य, अभि उपसर्गेण सह अर्च इति धातुः यप् प्रत्ययः। अव्ययम् गुरोः यदा भवन्तः सर्वे जानीयुः अथवा तुमुन् लप् ल्यप् प्रत्ययः यदा आगच्छति चेत् तत्पदम् अव्ययं भवति। तस्य कापि विशिष्ट विभक्तयः न भवति। अभ्यर्च्य, अभि अधिकम् अर्च धातोः ल्यप् प्रत्ययः। गुरोः सर्वे जानन्ति खलु? शब्दस्य वदतु, विवरणं करोतु दक्षा भगिनी। गुरोः अन्म्यूट् भवतु। उकारान् गुरु शब्द। हा, रीटा भगिनिना मया दक्षा भगिनीम् आहूतम्। गुरु गुरु इति उकारान्त पुल्लिङ्ग् शब्दः अस्ति। तस्य षष्ठी विभक्ते गुरोः। उत्तमं, गुरोः उत्तमम्। आश्रमम्, आश्रमम् इति द्वितीया विभक्ते कथं वच्मि? कः अन्तः? अन्तः किम्? अम् इति अन्तः न भवति। फलं मया वयं स्वीकुर्मः तर्हि तस्य अन्तः अम् भवति वा?
न फल इति शब्दस्य अन्तः किं भवति? न नपुंसकलिङ्ग अस्ति। अकारान्त शब्द, अकारान्त अकारान्त नपुंसकलिङ्ग शब्द फलम्। परन्तु यदा नपुंसकलिङ्गं द्योतयितुं वयम् अम् इति शब्दस्य प्रयोगं कुर्मः। अम् इति आदेशः भवति प्रथमा विभक्तौ। अस्तु, जग्मतुः यथा पूर्वमुक्तं गमृ गतौ इति धातोः कर्तरि लिटि लकार लिट् परस्मैपदिनः प्रथम पुरुषः द्विवचन रूपम्। जगाम, जग्मतुः, जग्मुः। प्रयतौ अत्र प्र उपसर्गेण सह यम् इति धातुः कतप् प्रत्ययः। प्रयत इति शब्द प्रातिपदिकं पुल्लिङ्ग प्रथमा द्विवचनं। प्रयतौ पवित्रौ पूतौ, so being purified. तौ दकारान्त तद् शब्दः पुल्लिङ्ग प्रथमा द्विवचनम्। अवगच्छन्ति वा सर्वे? एतस्मिन् श्लोके कापि शङ्का न भवेत्। महोदय एकं शङ्का अस्ति। एका शङ्का आश्रमम् अस्ति। एका शङ्का अस्ति। आश्रमम् आकारान्त नास्ति वा? न, आश्रम, आश्रम इति। यदि आश्रम आकारान्त भवति चेत् आश्रमा इति भवति खलु। लता शब्द पश्यतु, लता इति अस्ति तर्हि लताम् इति भवति। अत्र आश्रमम् इति अस्ति, आश्रमाम् इति नास्ति। अतः भवत्याः नाम एव स्वीकरोतु, कृष्णप्रिया इति आकारान्त स्त्रीलिङ्गशब्दः। तर्हि द्वितीया विभक्तौ किं भवति? कृष्णप्रियाम् खलु। आं महोदय, आं महोदय। अस्तु, धन्यवादः। अन्य कोऽपि प्रश्नः? I have a doubt in this prayatau. That yatau sounds like that. Yati prayatne iti dhatuh. Yati prayatne iti dhatu, but that is a different meaning altogether. I have to blow my head out because it was not fitting in this dhatu. So I found it out that is yam iti kaschit dhatu asti. Yam, there are 4 dhatus of yam. So I couldn't get the exact meaning which dhatu to take. So I didn't. Most probably it is it's the meaning of not providing any food, or to know to abstain from taking any food. And the other one is providing in abundance. They have the same meaning. Yam iti dhatoh. Apariveshane api bhavati, pariveshane api bhavati. So this is a very confusing dhatu. But so I have yatra not also fits in here, no? Because they are doing extra efforts. So this is the not trying. Here it is the meaning is pavitra. It's not trying. They are not trying. Here it is pavitram. After the puja, they got purified and then they went to the ashrama of his guru, Vasishtha. It is not that they are practicing anything or they are trying to do anything. They are actually going. Okay. No, I was just thinking putra kamyaya prayatau. I mean, even in the meaning of effort, it fits in. Maybe, but here prayatau is purified. It is tau putra tau prayatau. And after being purified, after the puja and everything, they get purified, and then they went ahead with to the Guru's ashrama. So yam is a dhatu, which is yam. purified. Yes, yam iti dhatu. Okay. Does yam mean purified? Purify? No, there are different meaning. That was I was discussing. Yam iti pariveshane, apariveshane api bhavati, uparane api bhavati, uparane avarane etadasham kinchit asti. There are 4 dhatuh of yam. Most probably it is the apariveshane iti rupam. So to keep it's not giving food or having some parigraha from something.
So not taking any food or anything, following some rules, like that. Aparigraha. अपरिग्रहः धन्यवादः व्रतमेव अस्तु महोदय एक डाउट अस्ति वदतु दंपति यह शब्द दम शब्दस्य अर्थ किं जायापति दैट इज ओके जायापति अस्ति एव परन्तु तस्य विकल्पेन जाया शब्द जाया इति पदस्य दम आदेशः भवति so you can use jayapati also and dampati also. There is no particular meaning as such, but as this was its usage, so jaya was being converted to dam. Okay, thank you. जायायाः पति कि जायापति जाया च पतिश्च in द्विवचनं both. द्वन्द्व समास. द्वन्द्व समास. तत्र पश्यतु जायात पतिश्च द्वन्द्व समास. हरि ओम. हरि ओम भगिनी. जाया शब्दस्य अर्थ पत्नी भवति वा पुत्री? भार्या. भार्या. धन्यवादः. कलत्र तस्य दाराः इति सर्वदा पुल्लिंग शब्द भवति, सर्वदा बहुवचने एव अस्य प्रयोगः भवति. दारः इति शब्दः मूल शब्दः, परन्तु दाराः इति एव प्रयोगं भवति. दाराः सर्वदा बहुवचन रूपेण एव तस्य प्रयोगः. तर्हि पत्नी भवति, भार्या अपि भवति, कलत्रम् इति नपुंसकलिङ्ग भवति, दारा इति पुल्लिंग शब्दः अपि भवति, परन्तु रामशब्दवत् दाराः इति भवति बहुवचने. अग्रिमं श्लोकं पश्यामः. इदानीं तयोः आश्रमं प्रति गमनं वर्णयति कविः. स्निग्धगम्भीरनिर्घोषम् एकं स्यन्दनमास्थितौ प्रावृष्येण्यं पयोवाहं विद्युतैरावताविव. स्निग्धगम्भीरनिर्घोषम् एकं स्यन्दनमास्थितौ प्रावृष्येण्यं पयोवाहं विद्युतैरावताविव. का वदति कृष्णप्रिया भगिनी? एक अनन्तरम् अहम् आगच्छामि. स्निग्धगम्भीरनिर्घोषम् द्विवारं स्निग्धगम्भीरनिर्दोषम् एकं स्यन्दनमास्थितौ स्निग्धगम्भीरनिर्घोषम् एकं स्यन्दनमास्थितौ प्रावृषेण्यं पयोवाहं विद्युतैरावताविव. स्निग्धगम्भीरनिर्घोषम् एकं स्यन्दनमास्थितौ प्रावृष्येण्यं पयोवाहं विद्युतैरावताविव. सम्पूर्णं श्लोकं स्निग्धगम्भीरनिर्घोषम् एकं स्यन्दनमास्थितौ प्रावृषेण्यं पयोवाहं विद्युदैरावताविव. उत्तमम्. एतदपि वक्तुं शक्नुमः. स्निग्धगम्भीरनिर्घोषमेकं स्यन्दनमास्थितौ. So there is no splitting of sandhi. If you are continuously chanting the shloka, you are not supposed to put a yati in between. Okay. स्निग्धगम्भीरनिर्घोषमेकं स्यन्दनमास्थितौ. स्निग्धगम्भीरनिर्घोषमेकं स्यन्दनमास्थितौ.
धन्यवादः। उत्तमम्। हा, का वक्तुम् इच्छति अनन्तरं? सिद्धगम्भीरनिर्घोषमेकं स्यन्दनमास्थितौ प्रावृक्ष्येणं पयोवाहं विद्युद्वैरावताविव। विद्युदैरावताविव। विद्युद्वैराववारिव। पुनः एकवारं। विद्युद्वैरावताविव। आदौ तस्य पदच्छेदं करोतु। विद्युत् ऐरावतौ इव। विद्युत् ऐरावतौ इव। इदानीं वदतु। विद्युद्वैरावताविव। विद्युदैरावताविव। विद्युदैरावताविव। विद्युद्वैरावताविव। भुवनेश्वरी भगिनी। अहं वदामि। हाँ, अनन्तरं। स्निग्धगम्भीरनिर्दोषमेकं स्यन्दनमास्थितौ प्रवृषेण्यं प्रावृषेण्यं पयोवाहं विद्युद्वैरावताविव तथाविव। रीटा भगिनी वदतु। स्निग्धगम्भीरनिर्घोषमेकं स्यन्दनमास्थितौ प्रावृषेण्यं पयोवाहं विद्युदैरावताविव। यदा वयं सम्पूर्णश्लोकं पठामः विदाउट गिविंग एनी यति, सो प्रावृषेण्यं पयोवाहं विद्युतैरावताविव। यत्र वकार अस्ति अनुस्वारस्य परे, यदा वकार अस्ति चेत् औ इति उच्चारणं भवेत्। औ। पयोवाहं विद्युतैरावताविव। यदा यकार अस्ति चेत् ऐ पयोवाहै। So I had written yesterday, I think, a message in the group. The pronunciation of anuswara, if they are followed by a vargiya vyanjana. So while writing, they are optional. So you may or may not write the Panchama Varna, but while pronunciation, it is almost compulsory, so that you have to use the Panchama Varna. And why is that? Because your jiva get familiar, or it is be ready that I will be using to from this to this Udgama Sthana. So if I have to from jiva muliya to talavya bhavati, so it will be ready. So just before anuswara, it will be ready. So when I say Ramam gacchati athva katham vadami, for a technical reason, say this is not correct, but Ramam gacchati, if you take this sort of an example, also this is not a correct grammatical sentence, but just to indicate Ramam gacchati, kakarasya kavargasya panchama varna, Ramam gacchati. You can write Ramam gacchati with anuswara, but at the time of pronunciation, Ramam gacchati. Ramai charati. Cha cha jha jha nya. Ramai charati. Ramam charati. Astu. I'm just indicating these are not correct sentences, because karta is I'm putting in a Dvitiya Vibhakti, but just to indicate the anuswara, the usage of anuswara. Suppose gramam chalati means how we were to use then? Ha, chalati cha cha jha jha nya. Gramai chalati. Nya. Cha cha jha jha nya. So gramam pathati. Papha babhama. अथवा पाठम पठति तर्हि अनुस्वारस्य परे पवर्ग अस्ति चेत् मकारस्य एव उच्चारणं भवति। परन्तु पादं चलति, यदा एक वाक्यम् आगच्छति तर्हि च छ ज ज य तर्हि पादै चलति, एतादृशाः उपयोगाः भवेयुः।
Astu. These are grammatically not correct sentences, but just to indicate the pronunciation, I have used these sentences. Okay. Oh. Now, anyone left for the Ucharanam wants to go ahead? अस्तु एकवारं अहं पुनः वदामि स्निग्धगम्भीरनिर्घोषमेकं स्यन्दनमास्थितौ प्रावृषेण्यं पयोवाहं विद्युदैरावताविव। पदच्छेदः करोतु कृपया। दक्षा भगिनी करोति वा? स्निग्ध गंभीर गंभीर गंभीरः गंभीर निर्घोषमेकं स्निग्ध गंभीर निर्घोष गंभीरः गंभीर समस्त पदमस्ति स्निग्ध गंभीर निर्घोषम समस्त पदम स्निग्ध गंभीर निर्घोषम एकम चंदनम आस्तितो प्रावृष्येण्यं पयोवाहं विद्युत ऐरावत वता इव वताव न संधि अस्ति पुनः पश्यतु का संधि भवति अत्र विद्युतैः न संधि संधि अन्य कोऽपि मा वदतु विद्युत ऐरावत अन्य कोऽपि न वदतु अहं पृच्छामि ऐरावत ऐरा विद्युत ऐरावत अतः समासः भवति खलु द्विवचने रूपं कथं भवति रामस्य द्विवचन रूपं कथं रामस्य द्विवचने रामः प्रथमा विभक्तौ द्विवचन रूपं प्रथमा रामः रामौ रामौ अनन्तरं तर्हि विद्युत ऐरावतौ इव अयादि संधि एचो यवा यावः यान्ता वान्ता आदेशः अस्तु पश्यतु अत्र विद्युत ऐरावतौ जष्ट्व संधि ऐरावतौ अधिकम इव यान्ता वान्ता आदेशः अथवा एचो यवा यावः व्हाटएवर अत्र अन्वयार्थम् आदौ वयं पश्यामः स्निग्ध गंभीर निर्घोषम स्निग्ध इत्युक्ते मधुरम so it is used in the sense of oily also but in this case it is opposite of karkasha snigdha madhuram dhvani madhura dhvani gambhirah भवन्तः सर्वे जानन्ति एव whatever you say having a base निर्घोषम इत्युक्ते शब्दः तस्य ध्वनिः तस्य सन्दनस्य ध्वनिः कीदृशी आसीत् मधुरं ध्वनिः तस्य निर्घोषं तस्य आसीत् इति वदति कीदृशं सन्दनम् इति स्निग्ध गंभीर निर्घोषम तस्य सन्दनस्य ध्वनिः कथम आसीत् मधुरम ध्वनिः means echo we can use no sound sound so when the ratham sandanam is a ratham chariot so what sort of a chariot was it so the chariot was emitting a beautiful sound and gambhir sound like a continuous sound like a megha okay so like in a vrishtikalaः megha katham garjanam karoti तादृशमेव तस्य ध्वनिः आयाति तस्मात् अत्र स वदति एकम् इति केवलं स्यन्दनम् इत्युक्ते रथं स्यन्द्यते इति स्यन्दनं स्यन्दनं तडित् इति चलति त्वरित् चलति इति स्यन्दनं प्रावृषेण्यं वर्षाकाले प्रावृषि इति वर्षाकाले
वर्षाकाले भवम् इति तद्धितपदं प्रावृष्येण न्येयं तथा द्वितीयवचनं पयोवाहं मेघं पयांसि वहति पयोवाहः तस्य द्वितीया विभक्तौ पयोवाहं विद्युत् ऐरावतो इव तडित् अभ्रमातङ्गः तडित् इत्युक्ते विद्युत् अभ्रमातङ्ग इज ऐरावत व्हाइट एलिफेंट ऐरावत इव सो आस्थितौ आरूढौ तौ जगमतुः they both went. What the Kavi wants to say is they have chosen a rath, a chariot, which was emitting a very low bass beautiful sound, madhur dhvani, like a megha in the Varsha Kala. Like a megha was doing the garjanam, and both, as we say in the पुराणम् अथवा अस्माकं शास्त्रेषु एतादृशं कथाः भवति यत् यथा मेघः आयन्ति चेत् तस्मात् विद्युत् तथा ऐरावतः अपि आगच्छति ऐरावत इन्द्रस्य हस्तः खलु तर्हि तस्मात् तस्य उपरि विद्युत् अपि भवति ऐरावतः अपि भवति यदा जे घोषं करोति विद्युत् प्रकाशमान विद्युत भवति परंतु यह घोषं करोति ऐरावतम. So the chariot was like a megha and Dilipa and Sudakshina was like vidyut electricity and Airavata like sitting on the chariot. So the comparison like the upma, just Kalidasasya upma, Kirishi upma prasti pashyatu. He was comparing chariot with a megha cloud, having in the not even only cloud but rainy season's cloud, because we were constantly thundering. When it is going, it is thundering. And how was it looking? Like it was just like a cloud is going with a vidyut or the electricity or thunderbolt and an Airavata. Similarly, this chariot is being adorned by Sudakshina and Dilipa. So they were looking similar. Upama alankara atra varnitah. यथा वृष्टिकाले मेघम् आरूढो विद्युत अभ्रमातङ्गः च गच्छतः. मेघम् आरूढो विद्युत अभ्रमातङ्ग इत्युक्ते ऐरावतः गच्छतः तथैव मधुरं गम्भीरं शब्दं कुर्वन्तम् एकमेव रथम् आरूढौ सुदक्षिणा दिलीपौ गुरोः वसिष्ठस्य आश्रमं गतवन्तौ. So what a beautiful upama is given. That's just Kavi's kalpana. And the beauty of the upama of Kavi Kalidasa, you just have to go each and every shloka, we will come across how that the prasthana is going, how the roads are there, how the wind is blowing, and you will realize the beauty of the Shastra, the Sahityam. अस्तु, एतावत् पर्यन्तं सर्वे अवगतवन्तः? पुनः एकवारं वदामि वा? महोदय, अभ्रमातङ्गौ इत्युक्ते? अभ्रमातङ्ग ऐरावत. अभ्र इत्युक्ते what you say in English? Mica. Mica like color, white color. Matanga is elephant. White elephant. So snigdha gambhira nirghosham. Snigdha is madhuram, ghosha gambhiram nirghosham. Nirghosha ityukte dhvanihi shabdah. यह स्यंदनम अथवा रथम मधुरम शब्दम करोति कुर्वन् गच्छति तादृशं रथम
आरूढौ तौ दंपती कीदृशौ तौ दृश्येते यथा प्रावृष्येण यथा वृष्टिकाले जाते मेघस्य उपरि यथा विद्युत ऐरावतौ दृश्यते तादृशमेव सुदक्षिणादिलीपो एव वर्तेते इति कवेः कल्पना। अत्र क्रियापदम् अध्याहारम् एतस्मिन् श्लोके क्रियापदम् अस्माभिः अध्याहर्तव्यं भवति। तादृशं अत्र नास्ति। नास्ति। त्रयः चत्वारः श्लोकाः वा भवन्ति, तेषु अस्माभिः अध्याहर्तव्यं भवति। Because we are continuing like atha I have said, so we have to take the anuvritti of the same shlokas, like tau jagmatuhu. So this will be a common factor of all. Tau jagmatuhu. Then kidrishau tau, we will have that accordingly with the definition or the upama of the visheshana. A megha iva madhuram gambhiram dhvanim. ध्वनि इत्यस्य अपरः अर्थः भवति निर्हादम् उत्पादयन् सः रथः प्रयाति। वृष्टिकाले मेघः मधुरं गम्भीरं शब्दं करोति। तत्र पश्यतु, शब्दं करोति अपि भवति, शब्दं करोति अपि भवति। शब्दं करोति, शब्दं करोति, शब्दं करोति. Understand the meaning? How do the pronunciation changes? Shabdam karoti, shabdam karoti. Parasavarna sandhi. So what I was trying to say is, namaste. What I was trying to say, when I am doing anuswar sandhi, when I am doing say shabdam karoti, so our jiva touches the next uchchara sthanam. Atra karoti agacchati chet tasya panchama varna agacchati tasmat jiva mulye bhavati. तादृशमेव अकुह विसर्जनीयानां कंठः इति कंठे इति भवति। यदा वयं मकारस्य उच्चारणं कुर्मः तर्हि पफ बभम अस्माकम् ओष्ठौ भवति। So there will be a change. So there will be a little break in the pronunciation of your shloka. If you don't want a yati in between, so you can continuously want to chant a shloka or a stotram, pronounce accordingly. If you want to do a yati or a stop, then you can put a makara. Right? Tam megham arudhau vidyut ऐरावतः च गच्छतः। मेघे यथा विद्युत् च ऐरावतः च आरूढौ भवतः तथा रथेऽस्मिन् सुदक्षिणादिलीपौ आसीनौ वसिष्ठमहर्षेः तपोवनं प्रति गत्प्रस्थितौ। सुदक्षिणादिलीपयोः रथः अपि मधुरं गम्भीरं शब्दं करोति स्म। तादृशम् एकमेव रथम् आरुह्य सुदक्षिणादिलीपौ पुरोः वसिष्ठस्य आश्रमं गतवन्तौ। अत्र सुदक्षिणायाः सादृश्यं विद्युत्लतायाः, सो लाइटनिंग, विद्युत्लताया तृतीया विभक्ति अस्ति चेत् विद्युल्तया सह तथा दिलीपस्य ऐरावता सह क्रियमाणः अस्ति। So Dilipa has been compared to Airavata and Sudakshina been compared to Vidyuta or Vidyut Lata. It's like lightning, thunderbolt. So English meaning, they drove in a single chariot, Ekam Syandanam Ashrito, which made a deep but agreeable sound and therefore looked like lightning and Airavata riding a cloud of the rainy season. Now, Vakya Vishleshanam Vibhakti. Idanim yatha asmabihi purvadrashtam kriyapadam asmabihi adhyahartavyam bhavati. Jagmatuhu adhyahartam vibhakti prathama vibhaktau tau iti api padam अस्माभिः अध्याहृतम्। आस्थितौ विद्युत् ऐरावतौ
इति प्रथमा विभक्तौ भवति। मोडमनानकाय बेबी नाई द्वितीया विभक्तौ स्यन्दनम् एकं स्निग्धगम्भीरनिर्घोषं पयोवाहं प्रावृष्येण्यम्। एतानि पदानि द्वितीया विभक्तौ भवन्ति। अव्ययम् इव। अस्तु, इदानीं चित्रेण माध्यमेन वयं पश्यामः। जग्मतुः आकाङ्क्षक्रमः कथं भवति? कौ जग्मतुः, तौ जग्मतुः। कौ कीदृशौ तौ? नाउ द विशेषण कम्स। आस्थितौ तौ गच्छतः अथवा जग्मतुः। इदानीं कर्म पुनः गत्यर्थक धातु अस्ति चेत् कर्मपदं प्राप्नोति यदा कुत्र भवति, परन्तु कर्मत्वं प्राप्नोति, अतः द्वितीया विभक्तौ आगच्छति। कुत्र आस्थितौ? स्यन्दनम् आस्थितौ, रथम् आस्थितौ। इदानीं कीदृशं रथम् आश्रितौ? स्निग्धगम्भीरनिर्घोषं स्यन्दनम् आस्थितौ तौ दम्पती गच्छतः अथवा जग्मतुः। पुनः कीदृशं स्यन्दनम्? एकं स्यन्दनम्। इदानीं पुनः एकम् अत्र आगच्छति। अत्र प्रावृष्येण्य पयोवाहम् इति आगच्छति। अत्र उपमा ददाति कवि। कीदृशः तस्य सन्दनम् अस्ति? कुत्र आस्थितौ? यथा प्रावृष्येण्य पयोवाहम् भवति, तस्य उपरि विद्युत् ऐरावतौ आस्थितौ भवतां, तादृशम् इव तौ दम्पती स्यन्दनम् आस्थितौ जग्मतुः। Just like the clouds of the rainy season, and as per our Puranam, the clouds are being ridden over by Vidyut, lightning, as well as Airavata. So both Sudakshina and Dilipa were looking like Vidyuta and Airavata riding on the cloud, or sitting on the cloud when they were sitting in the chariot, which was emanating agreeable but gambhira noise or sound. Okay. Snigdha gambhira dirghosham ekam स्यन्दनं प्रावृष्येण्यं पयोवाहं विद्युतैरावतौ इव आस्थितौ तौ गुरोः आश्रमं जग्मतुः. So we have taken this guroho ashramam jagmatuhu as a adhyartam. Kutra jagmatuhu, ashramam jagmatuhu. Just to complete the sentence, to provide the meaning. Vyakranushaha samasascha snigdha gambhira nirghosham. Snigdha asau gambhirascha snigdha gambhiraha. Dvandva samasaha. स्निग्धश्च असौ गंभीरश्च स्निग्ध गंभीरः द्वंद्व समासः. स्निग्ध गंभीरः निर्घोषः यस्य सः. ध्वनि निर्घोष इत्युक्ते शब्दः. स्निग्ध गंभीरः निर्घोषः यस्य सः. स्निग्ध गंभीर निर्घोषः तं बहुव्रीहि समासः. प्रकारान्त पुल्लिंग द्वितीया एकवचन. So the ratha having a snigdha gambhira sound, not the sound itself, but we are talking about the ratha having a deep and beautiful voice or sound, not voice, sound. Snigdha gambhira nirghosham yasya. Pravru. Kimapi vakta. Yeah, this asau usage. Adas shabda. Adas. I know, but I thought it is used only in karma dharya. In dvandva, you just say snigdha cha, gambhira cha. That is my understanding. Is it wrong?
Aso gambhirascha, snigdha gambhira. Okay, I will have to see. Maybe I will have to snigdha gambhira. There are two visheshana you wanted to say. स्निग्धः च गंभीरः च तदेव द्वंद्व में. Only in Karmadharya we use the. So you wanted me to change the Karmadhara, right? It will be Karmadhara instead of Dvandva. No, it's Asau will not be Asau then. Snigdha cha Gambhirah cha, because both are Visheshanams, no? For the Ghosha. Okay. So I am just I was trying to bifurcate Snigdha Gambhirah. So So it will be Snigdhascha Gambhirascha. So that will be Dvandva. Then I think we can do the Vigraha Vakyam in just like Snigdhascha Gambhirascha and then Snigdhascha Asau Gambhirascha. I think we can do that way only. Yes, also. Yes. Yeah. Snigdha Gambhirah cha Asau Nirghoshaha cha. I think that will be the Karmadharya after that, I think. I don't know. Okay, I'll just check it and come back. I'll just check it and come back. Astu. Anantaram Pravrusheniam Pravrushi Bhava. Pravrushti is Pravrushiti Vrishtikalaha. Pravrushi Bhavaha Pravrushenyaha. Atra Enya Pratyaya Bhavati. So don't worry about the Pratyaya. I'm just writing for the knowledge. Pravrushi Bhavaha Pravrushenyaha Tam. Tritya Vibhakti Bhavati. Tadhita Vrittihi. Pravrusha iti Pratipadikam Subantam. Pas Enya iti Pratyaya Bhavati. Pravrushenya iti Pratipadikam Tam iti Dvitiya Vibhakti Ekvachanam. Pakaranta Pullinga Dvitiya Ekvachanam. I will just write here. Payovaham. Payamsi vahati iti payovaha. Tam. Payamsi ichukche jalam. Payamsi vahati iti payovaha. Tam. Payovaham. Karanta Pullinga Dvitiya Ekvachan Upapada Samasa. Tatha Krutavrutti. Payas is also Dugdha, fellow. Payaha. Payaha, Payasi, Payamsi. So it refers to both water and milk? Yeah. There are overlapping of the meaning. Vidyudairavatav Visheshanam iti Vidyuta Iraha iti Apaha. How does Airavata Shabda come? Iraha ityukte Apaha. Apaha Santi Asmin iti Iravan. Iravat iti Pratipadikam. Samudraha. Yatha vayam janimah Samudramanthanam yatha jatam. Tasmateva Airavataha तस्य उद्गमः भवति. अतः ऐरावतः इति इरावतः अपत्यं पुमान् अपि वक्तुं शक्यते. तथा अत्र यथा एतदस्य अपि भवति आपः सन्ति अस्मिन् इति इरावानः तत्र भव ऐरावतः. So these are tadhita are very overlapping with each other. So we have two different meanings coming out. Iravataha apatyam puman Airavataha. So the son of Iravat is like a Sagara, son, Samudraha. So Samudrasya putraha iti Airavataha. Vidyutcha Airavatascha Dvandva Samasaha. Akaranta Pullinga Prathama Dvivachanam. Vidyut Airavatau. Syandanam. Akaranta Pullinga Dvitiya Ekvachanam. Syandate Chalati iti Syandanam.
अथ अत्र रथस्य इति पदस्य उपयोगः किमर्थं न कृतम् इति कविः वदति। स्यन्दनम् इत्युक्ते जलेन इव प्रभवति, प्रसरति इति वक्तुं शक्नुमः। Like a water, how speedily it goes. Similarly, his ratha was not just galloping, but he was speedily going like water. So स्यन्दते अथवा चलति, त्वरया चलति इति स्यन्दनम्। स्यन्द अधिकं युच् प्रत्ययः, स्यन्दन इति शब्द। एकम् इति अकारान्त पुल्लिंग द्वितीया एकवचनम्। इव अव्ययम्। आस्थितौ आकारान्त पुल्लिंग प्रथमा विवचनम्। आङ् इति उपसर्ग ष्ठा अथवा स्था धातोः तप् प्रत्ययः। आङ् उपसर्गेण सह ष्ठा अथवा स्था धातोः तप् प्रत्ययः भवति। आस्थितौ, आस्थित इति प्रातिपदिकम्, तस्य द्विवचन रूपम्। तौ वयं जानीमः दकारान्त तद् शब्दः प्रथमा सर्वनाम शब्दः, द्विवचनं पुल्लिङ्गम्। जग्मतुः गमृ गतौ इति धातोः कर्तरि लिटि परस्मैपदिनः प्रथम पुरुष द्विवचन रूपम्। यथा अस्मिन् श्लोके मया पूर्वम् उक्तम् उपमा अलङ्कार वर्तते। विद्युदैरावतौ इति उपमानम्। सुदक्षिणा उपमेयम्। So Sudakshina and Dilipa is being compared with lightning as well as Airavata. Upameya iva iti upamanvachaka shabdah. Asthitatvam, just riding, or arudhau iti sadharan dharma. As both lightning as well as Airavata are mounting on a megha, and here Dilipa and Sudakshina are mounting on a chariot, Chandanam. So this type of upma is given by Kavi Kadidasah. Astu समापयामः वा? शंका अस्ति चेत् प्रष्टव्या। महोदय, निर्घोष शब्द निर्घोष इत्युक्ते शब्दः, तस्य अर्थः इति शब्दः। Okay. Because ni, it has some negative meaning, so यस्य घोषः नास्ति इति निर्घोषः। okay. अत्र तस्य ध्वनिः इति अर्थः। अस्तु महोदय। अन्य कोऽपि प्रश्नः? अस्तु।